ॐ नमो भगवते वासुदेवाय। अष्टमस्कन्धः अथाष्टमोऽध्यायः। श्रीशुक उवाच। पीते गरे वृषाङ्केण प्रीतास्ते मरदानवाः। ममन्थुस्तरसा सिन्धुं हविर्धानि ततोऽभवत्। तामग्निहोत्रीमृषयो जगृहुर्ब्रह्मवादिनः। यज्ञस्य देवयानस्य मेध्याय हविषे नृप। तत उच्चैः श्रवानाम हयो भूच्चन्द्रपाण्डुरः। तस्मिन् बलिः स्पृहां चक्रे नेन्द्र ईश्वरशिक्षया। तत ऐरावतो नाम वारणेन्द्रो विनिर्गतः। दन्तैश्चतुर्भिः श्वेताद्रेर्हरन् भगवतो महिम्। कौस्तुभाख्यमभूद्रत्नं पद्मरागो महोदधेः। तस्मिन् हरिः स्पृहां चक्रे वक्षोऽलङ्करणे मणौ। ततो भवत्पारिजातः सुरलोकविभूषणं। पूरयत्यर्थिनो योऽर्थैः शश्वद्भुवि यथा भवान्। ततश्चाप्सरसो जाता निष्ककण्ठ्यः सुवाससः। रमण्यः स्वर्गिणां वल्गु गतिलीलावलोकनैः। ततश्चाविर्भूत् साक्षात् श्रीरमा भगवत्परा। रञ्जयन्ती दिशः कान्त्या विद्युत्सौदामनी यथा। तस्यां चक्रुः स्पृहां सर्वे ससुरासुरमानवाः। रूपौदार्यवयो वर्ण महिमाक्षिप्तचेतसः। तस्या आसनमानिन्ये महेन्द्रो महदद्भुतं। मूर्तिमत्यः सरिच्छ्रेष्ठा हेमकुम्भैर्जलं शुचि। आभिषेचनिका भूमि राहरत्सकलौषधीः। गावः पञ्चपवित्राणि वसन्तो मधुमाधवौ। ऋषयः कल्पयाञ्चक्रुरभिषेकं यथाविधि। जगुर्भद्राणि गन्धर्वा नट्यश्च नृतुर्जगुः। मेघामृदङ्गपणव मुरजानकगोमुखान् व्यनादयञ्छङ्खवेणु वीणास्तुमुलनिःस्वनान्। ततोऽभिशिशिचुर्देवीं श्रियं पद्मकरां सतीं। दिग्विभाः पूर्णकलशैः सूक्तवाक्यैर्दुजेरितैः। समुद्रः पीतकौशेय वाससि समुपाहरत्। वरुणः स्रजं वैजयन्तीं मधुना मत्तषट्पदां। भूषणानि विचित्राणि विश्वकर्मा प्रजापतिः। हारं सरस्वती पद्ममजो नागाश्च कुण्डले। ततः कृतस्वस्त्ययनोत्पलस्रजं नदद्विरेफां परिगृह्य पाणिना। चचालवक्त्रं सुकपोलकुण्डलं सव्रीडहासं दधति सुशोभनम्। स्तनद्वयं चातिकृशोदरी समं
निरन्तरं चन्दनकुङ्कुमोक्षितं ततस्ततो नो पुरवल्गुसिञ्जितैर्विसर्पति हेमलतेव सा बभौ विलोकयन्ति निरवद्यमात्मनः पदं ध्रुवं चाव्यभिचारि सद्गुणं गन्धर्वयक्षासुरसिद्धचारण त्रैविष्टपेयादिषु नान्वविन्दत नूनं तपो यस्य न मन्युनिर्जयो ज्ञानं क्वचित्तच्च न सङ्गवर्जितं कश्चिन्महास्तस्य न कामनिर्जयः स ईश्वरः किं परतो व्यपाश्रयः धर्मः क्वचित्तत्र न भूतसौहृदं त्यागः क्वचित्तत्र न मुक्तिकारणं वीर्यं नपुंसोस्त्यजवेगनिष्कृतं न हि द्वितीयो गुणसङ्गवर्जितः क्वचिच्चिरायुर्न हि शीलमङ्गलं क्वचित्तदप्यस्ति न वेद्यमायुषः यत्रो भयं कुत्र च सोऽप्यमङ्गलः सुमङ्गलः कश्चन काङ्क्षते हि माम् एवं विमृश्याव्यभिचारि सद्गुणैर्वरं निजैकाश्रयता गुणाश्रयं वव्रे वरं सर्वगुणैरपेक्षितं रमामुकुन्दं निरपेक्षमीप्सितम् तस्यां सदेशौ सतीं नवकञ्जमालां माद्यन्मधुव्रतवरूथगिरोपघुष्टां तस्थौ निधाय निकटे तदुरः स्वधाम सव्रीडहासविकसन्नयनेन याता तस्याः श्रियस्त्रिजगतो जनको जनन्या वक्षो निवासमकरोत्परमं विभूतेः श्रीः स्वाहा प्रजाः सकरुणेन निरीक्षणेन यत्र स्थितैधयत साधिपतिस्त्रिलोकान् शङ्खतूर्यमृदङ्गानां वादित्राणां पृथुः स्वनः देवानुगानां शस्त्रीणां नृत्यतां गायतामभूत् ब्रह्मरुद्राङ्गिरो मुख्याः सर्वे विश्वसृजो विभुम् ईडिरे वितथैर्मन्त्रैस्तल्लिङ्गैः पुष्पवर्षिणः श्रिया विलोकिता देवाः सप्रजापतयः प्रजाः शीलादिगुणसम्पन्ना लेभिरे निर्वृतिं पराम् निःसत्त्वालोलुपा राजन् निरुद्योगागतत्रपाः यदा चोपेक्षिता लक्ष्म्या बभूवुर्दैत्यदानवाः अथासीद्वारुणी देवी कन्या कमललोचना असुरा जगृहुस्तां वै हरेरनुमतेन ते अथो दधेर्मध्यमानात् काश्यपैरमृतार्थिभिः उदतिष्ठन् महाराज
पुरुषः परमाद्भुतः दीर्घपीवरदोर्दण्डः कम्बुग्रीवोरुणेक्षणः श्यामलस्तरुणः स्रग्वी सर्वाभरणभूषितः पीतवासः महोरस्कः सुमृष्टमणिकुण्डलः स्निग्धकुञ्चितकेशान्तः सुभगः सिंहविक्रमः अमृतापूर्णकलशं बिभ्रद्वलयभूषितः स वै भगवतः साक्षात् विष्णोरंशांशसम्भवः धन्वन्तरिरिति ख्यात आयुर्वेददृगिज्यभाक् तमालोक्यासुराः सर्वे कलशं चामृताभृतं लिप्सन्तः सर्ववस्तूनि कलशं तरसाहरन् नीयमाने सुरैस्तस्मिन् कलशे मृतभाजने विषण्णमनसो देवा हरिं शरणमाययुः इति तद्दैन्यमालोक्य भगवान् भृत्यकामकृत् मा खिद्यत मिथोऽर्थं वः साधयिष्ये स्वमायया मिथः कलिरभूतेषां तदर्थे तरसचेतसाम् अहं पूर्वं न त्वमिति प्रभो देवाः स्वं भागमर्हन्ति ये तुल्यायास हेतवः सत्रयाग इवैतस्मिन् नेषधर्मः सनातनः इति स्वान् प्रत्यसेधन् वै दैतेया जातमत्सराः दुर्बलाः प्रबलान् राजन् गृहीतकलशान् मुहुः एतस्मिन्नन्तरे विष्णुः सर्वोपायविदीश्वरः योषिद्रूपमनिर्देश्यं दधार परमाद्भुतं प्रेक्षणीयोत्पलश्यामं सर्वावयवसुन्दरं समानकर्णाभरणं सुकपोलोन्नसाननं नवयौवननिर्वृत्तस्तनभारकृशोदरं मुखामोदानुरक्ताली झङ्कारोद्विग्नलोचनं बिभ्रत्स्वकेशभारेण मालामुत्फुल्लमल्लिकां सुग्रीवकण्ठाभरणं सुभुजाङ्गदभूषितं विरजाम्बरसंवीत नितम्बद्वीपशोभया काञ्च्या प्रविलसद्वल्गु चलच्चरणनूपुरं सव्रीडस्मितविक्षिप्त भ्रूविलासावलोकनैः दैत्ययूथपचेतःसु काममुद्दीपयन्मुहुः। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायामष्टमस्कन्धे भगवन्मायोपलम्भनं नामाष्टमोऽध्यायः। श्रीकृष्णार्पणमस्तु।